प्रीतिं भक्तजनस्य यो जनयते विघ्नं विनिघ्नं स्मृतस्तं वृन्दारकवृन्दपन्दितपदं नत्वा मतङ्गाननं पाटिं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैर्लालित्यलीलावतीम्। श्रीमद्भास्कराचार्यैः उक्तम् एतत् सूत्रं वर्तते। एतस्मिन् सूत्रे घनस्य प्रक्रिये द्वे उक्ते। कति प्रक्रिये उक्ते? द्वे प्रक्रिये घनस्य। घनस्य इत्युक्ते घनकरणस्य द्वे प्रक्रिये एतस्मिन् सूत्रे उक्तं भास्कराचार्यैः। काता किंवा केते प्रक्रिये तरी या प्रथमा प्रक्रिया वर्तते सा समत्रिघातश्च घनः प्रदिष्टः इति यावत्पर्यन्तम् एव एका प्रक्रिया। द्वितीया प्रक्रिया च स्थाप्यो घनन्तस्य ततोऽन्त्यवर्गः आदित्रिनिघ्नस्तत आदिवर्गस्त्र्यन्त्याहतोथादिघनश्च सर्वे इति यावत्पर्यन्तं लीलावती ग्रन्थे उक्तं स तस्य संख्या वर्तते 24। एतस्य श्लोकस्य यः 25तमः श्लोकः अस्ति तस्य एकः पादः गृहीतः स्थानान्तरेण युता घनस्य। अतः सपादे श्लोके प्रक्रिये द्वे उक्ते। सपादे श्लोके इत्युक्ते सव्वा श्लोक सपादे श्लोके उक्तं द्वे प्रक्रिये। या प्रथमा प्रक्रिया वर्तते सा वर्तते समत्रिघातः घनः प्रदिष्टः। त्रिघातः सम इत्युक्ते मन्यता त्रय एतस्य घनः करणीयः वर्तते। तर्हि एतस्याः संख्यायाः कः घनः? तर्हि त्रिवारं गुणयेत् इत्युक्ते इत्थं लेखनीयं। कः भविष्यति इति या संख्या वर्तते एतां संख्यां त्रिभिः गुणिते सति कः आयाति? 9 आयाति। 9या संख्या वर्तते तां संख्यां त्रिभिः गुणिते सति कः आयाति? 47 आयाति। नहीं 27 इति आयाति। अतः त्रि एतस्य घन वर्तते 27 इति एका प्रक्रिया जाता अभूत पूर्णभूता। इयं प्रक्रिया प्रथमा। द्वितीया या प्रक्रिया वर्तते तर्हि तस्य इयं या प्रक्रिया वर्तते एकस्मिन् नाम एतस्याम् एव प्रक्रियायां 4 भागाः सन्ति। 4 भागाः इत्युक्ते वा एतद् भागः वर्तते अयं भागः स पञ्चमः मन्यताम्। इत्युक्ते भागः इत्युक्ते किं? स्टेप्। संस्कृतेतं सोपानः इत्यपि वक्तुं शक्नुवन्ति। तर्हि एतत् 5 सोपानाः सन्ति। एकः सोपानः अन्त्यस्य घनः स्थाप्यः। द्वितीयः सोपानः ततः अन्त्यवर्गः आदित्रिनिघ्नः स्थाप्यः। चतुर्थः सोपानः ततः आदिवर्गः त्र्यन्त्याहतः स्थाप्यः इति तृतीयः सोपानः। पंचमः सोपानः चतुर्थः सोपानः आदिघनः स्थाप्यः। पंचमः सर्वे स्थानान्तरेण युता इत्युक्ते संकलनं कृते सति संकलिते सति एतां चतुर्णां संकलनं कृते सति युता घनः स्यात् भाऊ इति अहम् आदौ उक्तवान् मराठ्यां। तर्हि घनः स्यात् त्याचा घन होईल भाऊ घनः स्यात्। द्वितीया प्रक्रिया एतस्यां प्रक्रियायां प्रथमः सोपानः कः? तर्हि अन्त्यस्य घनः। अत्र का संख्या वर्तते तस्याः घनः अत्र करणीयं वर्तते। तर्हि अहं वदन्नस्मि 24 संख्या वर्तते। एतस्याः संख्यायाः घनः कः इति प्रश्नः। तर्हि आदौ अत्र प्रथमः सोपानः वर्तते अन्त्यस्य घनः स्थाप्यः। तर्हि अन्त्यस्य इत्युक्ते अन्त्य कः आदि कः च। अतः 4 यद् वर्तते वा 4 या संख्या वर्तते सा संख्या का वर्तते?
आदिमा इयं संख्या का वर्तते आदिमा आदि संख्या इयं संख्या अन्त्य इत्युक्ते अन्तिमा इयं संख्या अन्तिमा चतस्रः आदिमा द्वे अन्तिमा संख्या। हा तरी इदानीं पश्येयुः अन्त्यस्य घणः स्थाप्यः प्रथम अन्त्यः कः वर्तते तर्हि द्वे अन्त्ये वर्तते अन्त्यः अस्ति अन्तिमा संख्या द्वे अस्ति अतः अन्त्यस्य घणः स्थाप्यः अन्त्यस्य घणः स्थाप्य अन्त्यः कः वर्तते द्वे तस्य घणः कः अस्ति अष्टौ है ना तस्य घन अतः द्वे इत्यस्य घन वर्तते अष्टौ इति। हाँ एकः सोपानः प्रथमः सोपानः जातः इदानीन्तनं द्वितीयायां प्रक्रियायां द्वितीयः सोपानः एतदस्ति अयमस्ति कः वर्तते ततः अन्त्यवर्गः अन्त्यः कः अस्ति द्वे का संख्या वर्तते अन्त्या द्वे तस्य किं करणीयं तस्य किं करणीयं घन अन्त्य न घन न अन्त्यवर्गः पुनः आदि अग्रे त्रीणि घ्नः पुनः आदि लेखनीम् आदि कः अस्ति का संख्या वर्तते आदिमा चत्वारः द्वे त्वम् उक्तवान् किल हाँ चत्वारः कैमरामैन तस्य फोकस कुत्र जातं न दृष्टवान् केनचिदपि अस्तु। हाँ तर्हि अन्त्यवर्गः त्रीणि घ्नः पुनः आदि च यत् कथं भवेत् द्वौ या संख्या द्वे वर्तते एतस्याः संख्यायाः वर्गः कः कृतिका कः का एतस्य कृतिका चत्वारः पुनः त्रिभिः गुणयेत् पुनश्च चतुर्भिः गुणयेत् एतं त्रिभिः गुणिते सति कः आयाति द्वादश आयाति द्वादशं चतुर्भिः गुणिते सति कः आयाति अष्टचत्वारिंशत् आयाति एतत् सोपानः द्वितीयः सोपानः अयं प्रथमः सोपानः तृतीयः सोपानः कः अस्ति आदिवर्गः अत्र कः आसीत् अन्त्यवर्गः इदानीन्तनं कः वर्तते आदिवर्गः आदि का संख्या वर्तते एतस्मिन् चतस्रः एतस्य वर्गः आदिवर्गः गुणिते नाम त्रिभिः गुणयेत् एतस्याः संख्यायाः कृतिं त्रिभिः गुणयेत् आदिवर्गः अन्तः पुनः अग्रे अन्त्याया संख्या वर्तते सापि लेखनीया चतस्रया संख्या वर्तते एतस्याः संख्यायाः कृतिः का वर्तते षोडश इत्थमेव नु त्रिभिः गुणिते सति कः आयाति अष्टचत्वारिंशत् आयाति तां संख्यां द्वाभ्यां गुणिते सति कः आयाति षण्णवति कः आयास्यति षण्णवति आयास्यति अयं सोपानः कः वर्तते तृतीयः सोपानः अग्रे चतुर्थः सोपानः किं वदति आदिघणः आदि संख्या का अस्ति चतस्रः तस्याः संख्यायाः घणः लेखनीयम् एतस्याः संख्यायाः घणः कः वर्तते 64 इत्युक्ते किं चतुष्षष्टिः आयाति चतुष्षष्टिः आयाति प्रथमः सोपानः स्थाप्यो घणोन्त्यस्य द्वितीयः सोपानः ततोन्त्यवर्गः तृतीयः सोपानः आदिवर्गस्त्र्यन्त्या हतः आदि वर्गस्त्र्यन्त्या हतः चतुर्थः सोपानः आदिघनश्च
घणः अग्रे किं करणीयं सर्वे सर्वे इत्युक्ते के सर्वे सर्वे सोपानाः सर्वे भागाः तेषां तेषु तेषु भागेषु यद् यत् फलं वर्तते तत् फलं वा तानि सर्वाणि फलानि सर्वे इति पदेन ग्रहणीयम् सर्वे इति पदेन ग्रहणीयं गृहीत्वा किं भविष्यति अत्र कः फलं वर्तते किं फलमस्ति अष्ट अत्र किं फलमस्ति अष्टचत्वारिंशत् अत्र किं फलमस्ति षण्णवतिः अत्र किं फलमस्ति चतुष्षष्टिः एतेषां सर्वेषां किं करणीयं स्थानान्तरेण युता एकं स्थानम् अग्रे अग्रे सारयित्वा च युता तेषां सर्वेषां संकलनं कृत्वा यद् उत्तरम् आयाति तदेव उत्तरं घणः स्यात् तेच उत्तर घन आहे अस्तु पश्येयुः हाँ प्रथमः सोपानः तस्य फलं किम् अष्ट अग्रिमः सोपानः तस्य फलं किम् अष्टचत्वारिंशत् अत्र या संख्या वर्तते अष्टचत्वारिंशत् कथं लेखनीयं वदति स्थानान्तरत्वेन एकं स्थानम् अग्रे सारित्वा अतः अष्ट अत्र लिखितं चत्वारः अत्र तृतीयः सोपानः तस्य फलं कः वर्तते षण्णवतिः इत्यत्र अपि एकं गृहं सारयित्वा अग्रे लेखनीयम् अत्र षण् अत्र नव चतुर्थः सोपानः तस्य फलं वर्तते चतुष्षष्टिः तत्फलमपि इत्थमेव लेखनीयम् एतेषां किं करणीयं संकलनं करणीयम् एतस्य स्थाने एतदेव संकलनं कृते सति 12 आयाति इत्यत्र 17 आयाति इत्यत्र च 12 आयाति एतेषाम् अत्र संकलनं कथं भविष्यति एतस्य स्थाने 4 लेखनीयं द्वौ एकं 7 च सम्मिल्य कः आयाति 8 एकं 2 च सम्मिल्य कः आयाति 3 एतस्य स्थाने एकैव लेखनीयम् अतः 24 एतस्याः संख्यायाः घनः कः वर्तते तर्हि 13,000 800 24 च अस्तु तर्हि ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पुंडलीकवरदा हरिविठ्ठल श्री ज्ञानदेव तुकाराम आदि शक्ति मुक्ताबाई की जय श्री गुरु वक्ते महाराज की जय सद्गुरु जोग महाराज की जय।